श्रीकृष्णस्तोत्रम्। पार्वत्योवाच भगवन् श्रोतुमिच्छामि यथा कृष्णः प्रसीदति विना जपं विना सेवां विना पूजामपि प्रभो। यथा कृष्णः प्रसन्नः स्यात् तमुपायं वदाधुना अन्यथा देवदेवेश पुरुषार्थो न सिद्ध्यति। शिव उवाच साधु पार्वती ते प्रश्न सावधानतया शृणु विना जपं विना सेवां विना पूजामपि प्रिये। यथा कृष्णः प्रसन्नः स्यात् तमुपायं वदामि ते जप सेवादिकं चापि विना स्तोत्रं न सिद्ध्यति। कीर्तिप्रियो हे भगवान् वरात्मा पुरुषोत्तम जपस्तन्मयता सिद्ध्यै सेवा स्वाचाररूपिणे स्तुतिः प्रसादन करे तस्मात् स्तोत्रं वदामि ते। सुदम्भो निधि मध्यस्थे रत्नद्वीपे मनोहरे नवखण्डात्मके तत्र नवरत्न विभूषिते तन्मध्ये चिन्तयेद्रम्यं मणिगृहमनोत्तमं परितो वनमालाभिः ललिताभिः विराजिते तत्र सञ्चिन्तयेच्चारु कुटिटमं सुमनोहरं चतुष्षष्ट्यामणिस्तम्भैश्चतुर्दिक्ष विराजितं तव सिंहासने ध्यायेत् कृष्णं कमललोचनम् अनर्घ्यरत्नजटिता मुकुटोज्ज्वलकुण्डलं सुस्मितं सुमुखाम्भोजं सखीवृन्दनिषेवितं स्वामिन्यश्लिष्टवामाङ्गं परमानन्दविग्रहम् एवं ध्यात्वा ततस्तोत्रं पठेत्सु विजितेन्द्रिया। अथ स्तोत्रम् कृष्णं कमलपत्राक्षं सच्चिदानन्दविग्रहं सखीयुतान्तरचरं प्रणमामि परात्परं शृङ्गाररसरूपाय परिपूर्णसुखात्मने राजीवारुणनेत्राय कोटिकन्दर्परूपिणे वेदाद्यागमरूपाय वेदविद्यास्वरूपिणे अवङ्गमनसा विषय निजलीला प्रवर्तिने नमः शुद्धाय पूर्णाय निरस्तगुणवृत्तये अखण्डाय निरंशाय निरावरणरूपिणे संयोग विप्रलम्बाख्या भेदभाव महाब्दये सदंस विश्वरूपाय चिदंसाक्षररूपिणे आनन्दांश स्वरूपाय सच्चिदानन्दरूपिणे मर्यादातीतरूपाय निराधाराय साक्षिणे माया प्रपञ्चदूराय नीलाचलविहारिणे माणिक्यपुष्परागाद्रि लीलाखेला प्रवर्तिने चिदन्तर्यामि रूपाय ब्रह्मानन्दस्वरूपिणे प्रमाणपथदूराय प्रमाणग्राह्यरूपिणे मायाकालुष्यहीनाय नमः कृष्णाय शम्भवे क्षरायाक्षररूपाय क्षराक्षरविलक्षणे तुरीयातीतरूपाय नमः पुरुषरूपिणे महाकामस्वरूपाय कामतत्त्वार्थवेदिने दशलीलाविहाराय सप्ततीर्थविहारिणे विहाररसपूर्णाय नमस्तुभ्यं कृपानिधे विरहानलसन्तप्ता भक्तचित्तोदयाय च आविष्कृत निजानन्द विफलीकृतमुक्तये द्वैताद्वैतमहामोह तमः पटलपाटिने जगदुत्पत्ति विलय। साक्षिणे अविकृताय च ईश्वराय निरेशाय निरस्ताखिलकर्मणे संसारध्वन्तसूर्याय पूतना प्राणहारिणे रासलीला विलासोर्मे पूरिताक्षरचेतसे स्वामिने नयनाम्भोज भावभेदकवेदिने केवलानन्दरूपाय नमः कृष्णाय वेदसे स्वामिने हृदयानन्द कन्दलाय तदात्मने संसारारण्यवेतेषु परिभ्रान्तात्मनेकदा पाहि मां कृपया नाथ तद्वियोगादिदुःखितां त्वमेव मातृपित्रादे बन्धुवर्गादयश्च ये विद्या वित्तं कुलं शील त्वत्तो मे नास्ति किञ्चन। यथा दारुमयी योषेत् चेष्टते शिल्पि शिक्षया अस्वतन्त्रा त्वया नाथ तथाहं विचरामि भो सर्वसाधनहीनां मां धर्माचार पराङ्मुखां पतितां भवपाथोदे परित्रातुं त्वामहंसि माया भ्रमणयन्त्रस्था मूर्ध्वादोभयविह्वलम् अदृष्ट निज सकेतां पाहि नाथ दयानिधे अनर्थेऽर्थदृशं मूढां विश्वस्तां भयदस्थले जागृतव्ये शयानां मां मुद्धरस्व दयापरः अतेतानागतभव सन्तान विवशान्तरां बिभेमि विमुखी भूय त्वत्तः कमललोचना मायालवणपाथोदे पयः पानरतां हिमां त्वत्सन्निध्य सुधा सिन्धो सामीप्य नयमाचिरं त्वद्वियोगार्तिमासाद्य यज्जेवामेति लज्जया दर्शयिष्ये कथनाथ मुखमेतद्विडम्बनम् प्राणनाथ वियोगेऽपि करोमि प्राणधारम् अनौचिते महत्येषां किं न लज्जयते हमां किं करोमि क्व गच्छामि कस्याग्रे प्रवदाम्यहम् उत्पद्यन्ते विलीयन्ते वृत्तयोब्धो यथोर्मयः अहं दुःखाकुलेदेन दुःखः न भवत्परः विज्ञाय प्राणनाथेदं यथेच्छसे तथा कुरु ततश्च प्रणमेत् कृष्णं भूयो भूयः कृताञ्जले इत्येतद्गुह्यमाख्यातं न वक्तव्यं गिरीन्द्रजे। एवं यस्तोति देवेशे त्रिकालं विजितेन्द्रिय आविर्भवति तच्चित्ते प्रेमरूपे स्वयं प्रभो आविर्भवति तच्चित्ते प्रेमरूपे स्वयं प्रभो आविर्भवति तच्चित्ते प्रेमरूपे स्वयं प्रभो। इति माहेश्वरतन्त्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्।